भर्तृहितार्थाय चरन्तं भर्तृशासनात् निबध्नन्ते दुरात्मानो न तु मे निष्कृति कृता सर्वेषामेव पर्याप्तो राक्षसानामहं युधि किं तु रामस्य प्रीत्यर्थं निष्विषहिष्येऽहमीदृशं लङ्काचारयितव्या मे पुनरेव भवेदिति रात्रौ न हि सुदृष्टा मे दुर्कर्मविधानतः अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये कामं बध्नन्तु मे भूयः पुच्छस्योद्दीपनेन च पीडां कुर्वन्ति रक्षांसि न मेऽस्ति मनसः श्रमः ततस्ते संवृताकारं सत्त्ववन्तं महाकपिं परिगृह्य युयुर्हृष्ट राक्षसा कपि कुञ्जरं शङ्खभेरीनिनादैश्च घोषयन्त स्वकर्मभिः राक्षसा क्रूरकर्माण चारयन्ति स्म ताम्बुरीम् अन्वीयमानो रक्षोभिर्ययौ सुखमरिन्दमः हनुमांश्चारयामास राक्षसानां महापुरीम् अतापश्यद्विमानानि विचित्राणि महाकविः संवृतान् भूमिभागांश्च सुविभक्तांश्च चत्वरान् रत्याश्च गृहसम्बाधाः कपिशृङ्गाटकाणि च तथा रत्योपरत्याश्च तथैव च गृहान्तरान् चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कपिं सर्वे चारयित्येव राक्षसाः श्रीबालवृत्तानिर्जग्मो तत्र तत्र कुतूहलात् तं प्रदीपेतलाङ्गूलं हनुमन्तं दिदृक्षवः दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनुमतः राक्षस्यस्ताविरूपाक्ष शंसुर्देव्यास्तदप्रियं यस्त्वया कृतसंवादः सीते ताम्रमुखकविः लाङ्गूलेन प्रदीप्तेन स एष परिणीयते श्रुत्वा तद्वचनं क्रूरमात्मापहरणोपमं वैदेही शोकसन्तप्ता हुताशनमुपागमत् मङ्गलाभिमुखी तस्य सा तदासीन्महाकपेः उपत्तस्ते विशालाक्षी प्रयता हव्यवाहनं यद्यस्ति पते शुश्रूषा यद्यस्ति चरितं तपः यदि वा द्वेकपत्नी त्वं शीतो भव हनुमतः यदि किञ्चिदनुक्रोशस्तस्य मय्यस्ति धीमतः यदि वा भाग्यशेषो मे शीतो भव हनुमतः यदि मां वृत्तसम्पन्नां तत्समागमलालसां
विजानाति धर्मात्मा चेतो भव हनुमतः यदि मां तारये धार्यः सुग्रीव सत्यसंगरः अस्मान् दुःखाम्बुसंरोधार्जितो भव हनुमतः ततस्तीक्ष्णार्चिरव्यग्र प्रदक्षिणशिखो नलः जज्ज्वालमृगशावाक्ष्याः शंसन्निव शुभं कपेः हनुमज्जनकश्चैव पुच्छानलयुतोऽनिलः ववौ स्वास्थ्यकरो देव्याः प्रालेयानिलशीतलः दह्यमाने चलाङ्गूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयं कस्मान्न मां दहति सर्वतः दृश्यते च महाज्वालः करोति च न मेरुजं शिशिरस्येव सम्पातो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदं व्यक्तं यद्दृष्टं प्लवतामया रामप्रभावादाश्चर्यं पर्वतसरितां पतौ यदि तावत्समुद्रस्य मैनाकस्य च धीमतः रामार्थं सम्भ्रमस्तात् दृक् किमग्निर्न करिष्यति।